अथ चतुस्त्रिंशोऽध्यायः। कर्कराशेः पुष्यनक्षत्रस्य तृतीयचरणम्। शिव उवाच मध्यदेशे वरारोहे लोहकारश्च तस्तिवान् हेमकारेति विख्यातो विष्णुव्रतरतः सदा। पत्नी तस्य प्रभा नाम्नीं पति शुश्रूषणे रता। धनधान्यसमायुक्तो महालोभेन संयुक्तः पुरे विख्यातयवनः तत्र नित्यं स तिष्ठति। गौरेकालोहकारेण बाल्यतः पालिता शिवे। एकस्मिन् दिवसे देवी पङ्कं मग्ना च गौर्वरा। तच्छ्रुत्वा लोहकारस्तु न गतस्तत्र वै शिवे। मृता रात्रौ तदा देवी पङ्के वैतरणी च सा। बहुकालेन भो देवी मरणं तस्य वै गृहे। तस्य पत्नी सती जाता सत्यलोके गतौ च तौ। दशलक्षमितं वर्षं सत्यलोके च तस्तिवान्। पुनः पुण्यक्षये जाते मर्त्यलोके तदाभवत्। मानुषशुभजन्मा च धनधान्यसमन्वितः। पत्न्या सह वरारोहे ब्राह्मणानां च सेवकः। पूर्वजन्मनि देवेशी पङ्के मग्ना न च यत्र गौः। न गतस्तत्र भो देवी तस्मात् पुत्रो न जायते। कन्या जाता पुरा देवी तस्या मृत्युश्च जायते। तदर्थं वाटिकां कूपं पथि मध्ये च कारयेत्। कुर्याच्चैव तुलादानं पात्राणि विविधानि च। गोयुग्मधृतकुम्भं च ब्राह्मणाय प्रदापयेत्। गायत्री मन्त्रजाप्यं च लक्षमेकं तु कारयेत्। होमं कुर्यात् ततो देवी तिलधान्यादितण्डुलैः। ब्राह्मणान् भोजये देवी शतसङ्ख्यान् वरानने। एवं कृत्वा वरारोहे पुत्रो भवति नान्यथा। वन्ध्यात्वं नाशमायाति व्याधिनाशो भवेद् ध्रुवम्। इति चतुस्त्रिंशोऽध्यायः।